मन्त्रपुष्पम् ॐ धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतस्य तस्रः तमेवं विद्वानमृतयः भवते नान्यः पन्था अयनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वन्नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वन्नारायणगुं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यश्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगुं हृदयं चाप्यथोमुखम् अथो दिष्ट्यापि तस्यान्तेनाभ्यामुपरितिष्ठते ज्वालमालाकुलं भाते विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्थलं वत्याकोशसन्निभम् तस्यान्तेषु सरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतोमुखः स्वाग्रभुग्युवजन् तिष्ठन्नाहारमजरः कविः श्रियगोधमदस्यायीरस्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादनमस्तकः तस्य मध्ये वह्निशिखा अनीयोर्धा व्यवस्थितः नीलतो यतमध्यस्तादुज्ज्वल्लेके भास्वरा नीवारशोकवत्तन्वी पीतावा स्वच्छणोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्चेन्द्रः सोऽक्षरः परमस्वराट् योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते अग्निर्वा अपामायतनम् आयतनवान् भवते यो अग्निरायतनं वेद आयतनवान् भवते आपो वा अग्निरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते वायुर्वा अपामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते असंवैतपन्नपामायतनम् आयतनवान् भवते यो मुष्यतवत आयतनं वेद आयतनवान् भवते आपो वा अमुष्यतवत आयतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते चन्द्रमा वा अपामायतनम् आयतनवान् भवते यश्चन्द्रमस आयतनं वेद आयतनवान् भवते आपो वै चन्द्रमस आयतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते नक्षत्राणि वा अपामायतनम् आयतनवान् भवते यो नक्षत्राणामायतनं वेद आयतनवान् भवते आपो वै नक्षत्राणामायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते पर्जन्यो वा अपामायतनम् आयतनवान् भवते यः पर्जन्यस्यायतनं वेद आयतनवान् भवते आपो वै पर्जन्यस्यायतनम्
आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद यो त्वनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति किं तद्विष्णोर्बलमाहुः कादिप्तिक्यं परायणम् एको यद्धारयद्देवः रेजते रोदसे मुभे पाताद्विष्णोर्बलमाहुः अक्षराब्धिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् राजाधिराजाय प्रसंह्य साहिरे नमो भयं वै श्रवणाय कुर्महे समे कामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तःशरदिभूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मः त्वं प्रजापतिः त्वं तदापः पोजो धीरसोऽमृतं ब्रह्मभूर्भुवत्सवरो ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो सततं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् हरिः ओम् धाता परस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतस्य तस्रः तमेवं विद्वानमृतयः भवते नान्यः पन्था अयनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वन्नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वन्नारायणगुं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वन्नारायणः परः नारायणपरोऽध्याताध्यानं नारायणः परः यश्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगुं हृदयं चाप्यथोमुखम् अथो निष्ट्यापि तस्यान्तेनाभ्यामुपरितिष्ठते ज्वालमालाकुलं भाते विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्थलं वत्याकोशसन्निभम् तस्यान्तेषु सरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतोमुखः स्वाग्रभुग्युवजन् तिष्ठन्नाहारमजरः कविः त्रियगोधमदस्यायैरस्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादनमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वव्यवस्थितः नीलतो यतमध्यस्तादुज्ज्वल्लेके बभास्वरा नीवारशोकवत्तन्वी पीतावा स्वच्छणोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः
स ब्रह्म स शिवः स हरिश्चेन्द्रः सोऽक्षर परमस्वराट् योपाम् पुष्पम् वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते अग्निर्वा अपामायतनम् आयतनवान् भवते यो अग्निरायतनम् वेद आयतनवान् भवते आपो वा अग्निरायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते वायुर्वा अपामायतनम् आयतनवान् भवते यो वायोरायतनम् वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते असंवैतपन्नपामायतनम् आयतनवान् भवते यो मुष्यतवत आयतनम् वेद आयतनवान् भवते आपो वा अमुष्यतवत आयतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते चन्द्रमा वा अपामायतनम् आयतनवान् भवते यश्चन्द्रमस आयतनम् वेद आयतनवान् भवते आपो वै चन्द्रमस आयतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते नक्षत्राणि वा अपामायतनम् आयतनवान् भवते यो नक्षत्राणामायतनम् वेद आयतनवान् भवते आपो वै नक्षत्राणामायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते पर्जन्यो वा अपामायतनम् आयतनवान् भवते यः पर्जन्यस्यायतनम् वेद आयतनवान् भवते आपो वै पर्जन्यस्यायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते संवत्सरो वा अपामायतनम् आयतनवान् भवते यः संवत्सरस्यायतनम् वेद आयतनवान् भवते आपो वै संवत्सरस्यायतनम् आयतनवान् भवते एवम् वेद यो त्वनाभम् प्रतिष्ठिताम् वेद प्रत्येव तिष्ठते किम् तद्विष्णोर्बलमाहुः कादिप्तिक्यम् परायणम् एको यद्धारयद्देवः रेजते रोदसे बुभे पाताद्विष्णोर्बलमाहुः अक्षराद्दित्युच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् राजाधिराजाय प्रसंह्य साहिने नमो भयम् वै श्रवणाय कुर्महे समे कामाङ्कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तःशरदिभूतेषु गुहायाम् विश्वमूर्तिषु त्वम् यज्ञस्त्वम् वषट्कारस्त्वमिन्द्रस्तगुम् रुद्रस्त्वम् विष्णुस्त्वम् ब्रह्मः त्वम् प्रजापतिः त्वम् तदापः पोजो धीरसोऽमृतम् ब्रह्मभूर्भुवत्सवरो ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो तदगम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतुम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् हरिः ओम्।